षष्ठोऽध्यायः। कुमार ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैर्वसुभिश्चैव प्रायः साध्यो विधिस्मृतः। दैवज्ञं तु समाहूय मुहूर्तं पृच्छ्य यत्नतः विवाहे यादृशं वित्तं तदृशं परिकल्पयेत्। नभस्य आश्विनोर्जौ च मार्गशीर्षः शुचिर्नभाः एते मासाः कथारम्भे श्रोतॄणां मोक्षसूचकाः। मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्चेतरे चात्र कर्तव्यासोद्यमाश्च ये। देशे देशे तथा सेयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा चात्र आगन्तव्यं कुटुम्बिभिः। दूरे हरिकथा केचित् दूरे चाच्युतकीर्तनाः स्त्रियः शूद्रादयो ये च तेषां बोधो यतो भवेत्। देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेष्वेव पत्रं प्रेष्यं च तल्लेखनमितीरितम्। सतां समाजो भविता सप्तरात्रं सुदुर्लभम् अपूर्वरसरूपैव कथा चात्र भविष्यति। श्रीमद्भागवतपीयूषपानाय रसलम्पटाः भवन्तश्च तथा शीघ्रमायात प्रेमतत्पराः। नावकाश कदाचिच्चिच्छेद्दिनमात्रं तथापि तु सर्वथा गमनं कार्यं क्षणोत्रैव सुदुर्लभः। एवमाकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत्। तीर्थे वापि वने वापि गृहे वा श्रवणं मतम्। विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलम्। शोधनं मार्जनं भूमिर्लेपनं धातुमण्डनं गृहोपस्करमुद्धृत्य गृहकोणे निवेशयेत्। अर्वाक् पञ्चाहतो यत्नादास्तीर्णानि प्रमेलयेत्। कर्तव्यो मण्डपप्रोच्चैः कदलीखण्डमण्डितः फलपुष्पादलैर्विश्वग्वितानेन विराजितः। चतुर्दिक्षु ध्वजारोपो बहु सम्यद्विराजितः। ऊर्ध्वं सप्तैव लोकाश्च कल्पनीयाः सविस्तरम्। तेषु विप्राविरक्ताश्च स्थापनीयाः प्रबोध्य च। पूर्वं तेषामासनानि कर्तव्यानि यथोत्तरम्। वक्तुश्चापि तदा दिव्यमासनं परिकल्पयेत्। उदङ्मुखो भवेद्वक्ता श्रोता वै प्राङ्मुखस्तदा। प्राङ्मुखश्चेद्भवेद्वक्ता श्रोता चोदङ्मुखस्तदा। अथवा पूर्वदिग्नेय पूज्यपूजकमद्यतः श्रोतॄणामागमे प्रोक्ता देशकालादिकोविदैः। विरक्तो वैष्णवी विप्रो वेदशास्त्रविसिद्धिकृत्। दृष्टान्तकुशलो धीरो वक्ता कार्योऽति निःस्पृहः। अनेकधर्मविभ्रान्तास्त्रैणाः पाखण्डवादिनः। शुकशास्त्रकथोच्चारे त्याज्यास्ते यदि पण्डिताः। वक्तुः पार्श्वे सहायार्थमन्यस्थाप्यस्तथाविधः। पण्डितसंशयच्छेत्ता लोकबोधनतत्परः। वक्त्राक्षौरं प्रकर्तव्यं दीनादर्वाग्व्रताप्तये। अरुणोदये सौर्निर्वत्य शौचं स्नानं समाचरेत्। नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथाविघ्नविघाताय गणनाथं प्रपूजयेत्। पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत्। मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिस्तथा। कृष्णमुद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात्। प्रदक्षिणनमस्कारान् पूजान्ते स्तुतिमाचरेत्। संसारसागरे मग्नं दीनं मां करुणानिधे। कर्ममोहागृहीताङ्गं मामुद्धर भवार्णवात्। श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता। ततस्तु श्रीफलं धृत्वा नमस्कारं समाचरेत्। स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा।
श्रीमद्भागवताख्योऽयं प्रत्यक्षः कृष्ण एव हि स्वीकृतोऽसि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयोऽयं सफलः सर्वथा त्वया निर्विघ्नेनैव कर्तव्यो दासोऽहं तव केशव। एवं दीनवच प्रोच्य वक्तारं चाथ पूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्तवेत् शुकरूप प्रबोधज्ञ सर्वशास्त्रविशारद एतत्कथाप्रकाशेन मदज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यश्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैर्हरेर्जाप्यं द्वादशाक्षरविद्यया ब्राह्मणान् वैष्णवांश्चान्यान् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्ताज्ञा स्वयमासनमाविशेत् लोकवित्तधनागारपुत्रचिन्तां युधस्य च कथाचित्तः शुद्धमतिः स लभेत् फलमुत्तमम् आसूर्योदयमारभ्य सार्धत्रिप्रहरान्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथाविरामः कर्तव्यो मध्याह्ने घटिकाद्वयं तत्कथामनुकार्यं वै कीर्तनं वैष्णवैस्तदा मलमूत्रजयार्थं हि लब्ध्वाहारः सुखावहः हविष्यान्नेन कर्तव्यो एकवारं कथार्थिना अपोष्य सप्तरात्रं वै शक्तिश्चेच्छृणुयात् तदा घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फलाहारेण वा श्राव्यमेकभक्तेन वा पुनः सुखसाध्यं भवेद्यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं नोपवासो वरः प्रोक्तः कथाविघ्नकरो यदि सप्ताहव्रतीनां पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां नाधिकारः कथाश्रवे ब्रह्मचर्यमदसुप्तिपत्रावल्यां च भोजनं कथासमाप्तौ भुक्तिं च कुर्यान्नित्यं कथाव्रते द्विदलं मधुतैलं च गरिष्ठान्नं तथैव च भावदुष्टं पर्युषितं जह्यान्नित्यं कथाव्रते कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेच्च कथाव्रते वेदवैष्णवविप्राणां गुरुगोव्रतीनां तथा स्त्रीराजमहतां नित्यां वर्जयेद्यः कथाव्रते रजस्वलान्त्यजम्लेच्छ पतितव्रात्यकैस्तथा द्विजद्विद्वेदबाह्यैश्च न वदेद्यः कथाव्रते सत्यं शौचं दयां मौनमार्जवं विनयं तथा उदारमासनं तद्वदेवं कुर्यात् कथाव्रते दरिद्रश्च क्षयी रोगी निर्भाग्यः पापकर्मवान् अनपत्यो मोक्षकामः शृणुयाच्च कथामिमाम् अपुष्पाकाकवन्ध्या च वन्द्याया च मृतार्भका स्रवद्गर्भा च या नारी तया श्राव्यः प्रयत्नतः एतेषु विधिना श्रावे तदक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिमुद्यापनमथाचरेत् जन्माष्टमी व्रतमिव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चिन्नेषु भक्तेषु प्रायो नोद्यापनाग्रहः श्रवणेनैव पूतास्ते निष्कामा वैष्णवायतः एवं नगाः यज्ञेऽस्मिन् समाप्ते श्रोतृभिस्तदा पुस्तकस्य च वक्तुश्च पूजाकार्यातिभक्तितः प्रसादतुलसीमाला श्रोतृभ्यश्चाधीयतां मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमःशब्दं शङ्खशब्दं चकारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तमन्नं च दीयतां विरक्तश्चेद्भवेच्छ्रोता गीतावाच्या परेहनि गृहस्थ चेत्तदा होम कर्तव्यः कर्मशान्तये प्रतिश्लोकं च जुहुयाद्विधिनादशमस्य च पायसं मधुसर्पीर्षतीलान्नादिकसंयुतम् अथवा हवनं कुर्याद् गायत्र्यासु समाहितः
तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होमाशक्तौ बुधो हौम्यं दद्यात् तत्फलसिद्धये नानाच्छिद्रनिरोधार्थं न्यूनतादिकतानयोः दोषयोः प्रशमार्थं च पठेन्नाम सहस्रकं तेन स्यात् तत्फलं सर्वं नास्त्यस्मादधिकं यतः 12 ब्राह्मणान् पश्चात् भोजयन्मधुपायसैः दध्यात् सुवर्णधेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमितं स्वर्णसिंहं विधाय च तत्रास्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्यावाहनाद्यैस्तदुपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यतात्मने आचार्याय सुधीर्दत्वा मुक्तस्याद्भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं फलम् धर्मकामार्थमोक्षाणां साधनं स्यान्न संशयः कुमाराऊचुः इति ते कथितं सर्वं किं भूय श्रोतुमिच्छसि श्रीमद्भागवतेनैव भुक्तिमुक्तिकरे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुर्भागवतीं कथां सर्वपापहरां पुण्यं भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियमात्मनां कथाविधि ततो देवं तुष्टुवुः पुरुषोत्तमम् तदन्ते ज्ञानवैराग्यभक्तीनां पुष्टता परा तारुण्यं परमं चाभूत् सर्वभूतमनोहरम् नारदश्च कृतार्थोऽभूत् सिद्धे स्वीये मनोरथे पुलकीकृतसर्वाङ्गः परमानन्दसंवृतः एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाच कृताञ्जलिः नारद उवाच धन्योऽस्म्यनुगृहीतोऽस्मि भवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः श्रवणं सर्वधर्मेभ्यो वरं मन्ये तपोधनाः वैकुंठस्थो यतः कृष्णश्रवणाद्यस्य लभ्यते सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् समायातः शुको योगेश्वरस्तदा तत्राययौ 16 वार्षिकस्तदा व्यासात्मजो ज्ञानमहाब्धिचन्द्रमा कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्या परमोरुतेजसं सद्यः समुत्थाय ददुर्महासनम् प्रीत्या सुरर्षिस्तमपूजयत्सुखं स्थितो वदत्सं शृणुतामलां गिरम् श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं शुकमुखादमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहुरसिका भुवि भावुका धर्मप्रौञ्जितकैत्रवोऽत्र परमो निर्मत्सराणां शतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वर सद्योरद्यवरुध्यतेऽत्र कृतिभिः शुश्रूषुभिस्तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्यमेवममलं नानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरो भक्त्या विमुच्येन्नरः स्वर्गे सत्ये च कैलासे वैकुण्ठे न्यास्त्ययं रसः अतः पिबन्तु सद्भक्त्या मामुञ्चत कर्हि चेत् सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत् प्रह्लादबल्योद्धवफाल्गुनादिभिर्वृतः सुरर्षिस्तमपूजयच्च तान् दृष्ट्वा प्रसन्नं महदाशने हरिं ते चक्रिरे कीर्तनमग्रतस्तदा भवो भवान्यः कमलासनस्तु तत्रागमन् कीर्तनदर्शनाय
प्रह्लादस्तालधारे तरलगतितया चोद्दभः कांस्यधारे वीणाधारे सुरर्षेश्वरकुशलतया रागकर्तार्जुनोऽभूत् इन्द्रो वादीन्मृदङ्ग जय जय सुकरः कीर्तनं ते कुमारा यत्राग्रे भाववक्ता सरसरचनया व्यासपुत्रो बभूव ननर्तमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवस्तु तेजसाम् अलौकिकं कीर्तनमेतदीक्ष्य हरिप्रसन्नोऽपि वचो ब्रवीत्तत् मत्तो वरं भागवता वृणुध्वं प्रीतः कथा कीर्तनतोऽस्मि साम्प्रतम् श्रुत्वेति तद्वाक्यमतिप्रसन्ना प्रेमार्द्रचित्ता हरिमुचिरेते न गाह गाथाशु च सर्वभक्तैरेभिस्त्वया भाव्यमिति प्रयत्नात् मनोरथोऽयं परिपूरणीयस्तथेति चोत्वान्तरधीयताच्युतः ततो न मत्तच्चरणेषु नारदस्तथा शुकादीनपि तापसंश्च अथ प्ररुष्टाः परिनष्टमोहाः सर्वे यजुःप्रीतकथामृतास्ते भक्तिसुताभ्यां सह रक्तिसासा शास्त्रे स्वकीयेऽपि तदा शुकुने अथो हरिर्भागवतस्य सेवनाच्चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातिनानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच शुकेनोक्तं कदा राज्ञे गोकर्णेन कदा पुनः सुरर्षये कथा ब्राह्म्यैश्चिन्दी मे संशयं त्विमं। सूत उवाच आकृष्णनिर्गमात् 30 वर्षाधिकगते कलौ नवमीतो नवस्ये च कथारम्भं शुकोऽकरोत्। परीक्षेच्छ्रवणान्ते च कलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजो कथयत्कथां। तस्मादपि कलौ प्राप्ते 30 वर्षगते सति उचुरुर्जेसिते पक्षे नवम्यां ब्रह्मणः सुताः। इत्येतत्ते समाख्यातं यत्पृष्टोऽहं त्वया नघ कलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मषनाशनं च मुक्त्यैकहेतुमिह भक्तिविलासकारी। शन्तः कथानकमिदं पिबतादरेण लोके हितार्थपरिशीलनसेवया किं स्वपुरुषमपि वीक्ष्य पासहन्तं वदति यमः किल तस्य कर्णमूले। परिहर भगवत्कथासु मत्तान् प्रभुरहमन्यऋणां न वैष्णवानाम्। असारे संसारे विषयविषसङ्गाकुलधिया क्षणार्धं क्षेमार्धं पिबत शुकगाथातुलसुधाम्। किमर्थं व्यर्थं भो व्रजत कुपथे कुत्सितकथे परीक्षित्साक्षित् यच्छ्रवणगतमुक्त्युक्तिकथने। रसप्रवाहसंस्थेन श्रीशुकेनेरिता कथं कण्ठे सम्बध्यते येन स वैष्णवप्रभुर्भवेत्। इति च परमगुह्यं सर्वसिद्धान्तसिद्धं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य। जगति सुखकथातो निर्मलं नास्ति किञ्चित् पिब परशुकहेतुर्द्वादशस्कन्धसारम्। एतां यो निततया शृणोति भक्त्या यश्चैनां कथयति शुद्धवैष्णवाग्रे तौ सम्यग्विधिकरणात् फलं लभैते याथार्थ्यान्न हि भुवने किमप्यसाध्यम्। जय जय श्रीपद्मपुराणे उत्तरे खण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम षष्ठोऽध्यायः। कृष्णार्पणमस्तु।